सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैः यातः पुरीम् ईक्षितुं प्रापो राजपदं शिरश्रुधिधृत व्यालोककौतूहल त्रिपुंसोद्यतगण्यपुण्यनिगलैः आकृष्यमाणोऽनु किं त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत् हारिण्यस्तदुरस्तलीद्वदयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताकचौघरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सत्यस्तस्य करेण शीर्षमकृताः सोऽप्यापपुण्यां गतिम् भूयो वायकमेकमायतमतिं तोषेण वेषोचितं दाश्वांसं स्वपदं निनेत सुकृतं को वेद जीवात्मनां मालाभिस्तभगैस्तवैरभिः पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मीं च लक्ष्मीपते कुब्जाम् अब्जविलोचनां पतिपुनर्दृष्ट्वाङ्गरागे दया दत्ते साधु किलाङ्गरागमदताः तस्या महान्तं हृदि चित्तस्तामृजुतामतः प्रतयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुतनयः तावत् जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नादिष्टं बदः यदोत्य विपुलाम् आर्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् आलेपदात्र्यातया दूरात् कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमिदत्वदागम महाहर्षोल्लसद्देवकी वक्षोजप्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैः दूरेण तत्तान्तरः षड्भिर्भूषितमर्चितं वरधनुर्मामेति वादात्पुरः प्रागृह्णा समरोपयः किल समा क्राङ्क्षीरबाङ्क्षीरपि श्वक्कं सक्षभनोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापत्वं समहाध्वनिस्तव विभो देवान् अरोमाञ्चयत् कंसस्यापि च पेपदुस्तदुदितः कोदण्डखण्डद्वयी चण्डाप्याहतरक्षिपूरुषरवैः उद्गूलितो भूत्वया शिष्टैर्दुष्टजनैष्टदृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदानासह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन् अवतारकार्यघटनात् वातेश संरक्ष मां
सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।